में मनः शिव संकल्पमस्तु। अयि भो भारतस्य भविष्णवः युवानः अस्माकं श्री सोमनाथ संस्कृत विश्वविद्यालयस्य माननीयानां कुलपतिवर्याणां माननीयानां कुलसचिववर्याणां च अनुग्रहेण प्रवर्तितोऽयं कार्यक्रमः। अस्मिन् च कार्यक्रमे मदीयं व्याख्यानम् अद्यतनीयम् अस्ति यत् वैदिक लौकिक संस्कृत भाषा भेदः लौकिक संस्कृत वैदिक संस्कृतयोर्मध्ये वो विशेषः इति अभिप्रायः। इतः पूर्वं भाषा नास्ति इत्यत्र किञ्चित् मम व्याख्यानं वर्तते। सर्वप्रथमं तदेव श्रोतव्यम्। भाषास्ति अभिव्यक्ति साधनम्। भारतीय भाषा चिंतन परंपरानुसारं वाचः परावाक् पश्यन्ती वाक् मध्यमा वाक् वैखरी चेति चत्वारः स्तराः भवन्ति। यथा उक्तं ऋग्वेदे चत्वारि वाक् परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहात्रीणि नीतानि गयन्ति तुरीयं वाचो मनुष्या वदन्ति इति। अत्र वैखर्यामेव भाषा विचार प्रसंगो अवलोक्यते। अन्यासां परापश्यन्ति मध्यमानां प्रायशः अध्यात्म विज्ञान विशेष संबद्धत्वात्। भाषा शब्दस्य निष्पत्तिर्भवति भाष अङ् टापि कृते च। अतः अस्यार्थो भवति यत् मनोभावानाम् अभिव्यक्तीकरणम् अक्षर समूहात्मक पद समूह व्यवहारः मानव जीवने। भाषा चैतन्यम् अपेक्षते, ध्वनिस्तु संयोग प्रधान शब्दो वा अपेक्षते। अर्थात भाषा शब्दश्च उभयत्र तावत् शब्दत्वं तु राजते, परंतु भाषा शब्दः ध्वनि वा उभयोर्मध्ये को विशेषः इत्यत्र कश्चित् जिज्ञासते चेत् उत्तरमस्ति भाषा चैतन्यम् अपेक्षते, ध्वनिस्तु संयोग प्रधान इत्यादि। अतएव जीव समूहस्य समाजस्य वा व्यावहारिक साधनमेव भाषा उच्यते। अत्र आत्मनः ज्ञानस्य इच्छायाः इन्द्रियाणां प्रयत्नस्य च सहयोगो अपेक्षितो भवति। अक्षर माध्यमेनैव उच्चारण प्रयत्नादीनाम् उच्चारण अंगानां च संकेतः शास्त्रे प्रदत्तः वर्तते। अतएव भगवान् कृष्णः कथयति गीतायाम् अक्षराणाम् अकारोऽस्मि इति। तादृक् अक्षर व्यंजन समूह निर्मित पद समूहेन मनोभावं व्यावहारिक सत्तायां मानवो जद अभिव्यनक्ति तदेव भाषा रूपं वैखर्याः। अतएव पाश्चात्य विचारकेषु जैस्पर्शन प्रवृत्तयः भाषोत्पत्ति विषये तस्याः विकास विषये च गभीरं चिन्तनं प्रस्तुवन्ति। तत्रैव केषाञ्चित् भावा अत्र वाक्यगतान् शब्दान् अभिलक्ष्य उच्यन्ते। भावा अत्र उच्यन्ते। वाक्येषु पदानां भूमिका बृहती भवति यथा वयं जानीमः। अत्र तु भारतीय दर्शन शास्त्रेषु भूयान् विचारो विहितोऽस्ति शाब्द बोधमाश्रित्य, परन्तु केचन अन्येपि पाश्चात्य विद्वांसः पतंजलि मुनेः आंशिक भावम् अनुसरन्तः स्वकीय विचारान् शब्दानां विषये प्रस्तुवन्ति। सर्वप्रथमं तु पतंजलि मुनेः भावः शब्द विचारः चर्चायां प्रस्तूयते। यद्यपि पशपशान्निके अति गभीरो विचारः विहितोऽस्ति, तथापि
तस्य छाया तेष्वपि विद्वत्सु अतएव पाश्चात्य विचारकेषु जयस्पर्शन प्रवृत्तया भाषोत्पत्ति विषये तस्याः विकास विषये च गभीरं चिन्तनं प्रस्तुवन्ति। तत्रैव केषाञ्चित् भावः अत्र वाक्यगतान् शब्दान् अभिलक्ष्य उच्यन्ते। वाक्येषु पदानां भूमिका बृहती भवति इति यथा वयं जानीमः। अत्र तु भारतीय दर्शन शास्त्रेषु भूयान् विचारो भीतोऽस्ति शाब्दबोधमाश्रित्य, परन्तु केचन अन्येपि पाश्चात्य विद्वांसः पतंजलि मुनेः आंशिक भावम् अनुसरन्तः स्वकीय विचारान् शब्दानां विषये प्रस्तुवन्ति। सर्वप्रथमं तु पतंजलि मुनेः भावः शब्द विचार चर्चायां यत् वर्तते तस्मिन् संदर्भे पश्पशान्निके अति गभीरो विचारः भीतोऽस्ति। यथा पतंजलि कथयति अथ शब्दानुशासनम्। अत्र शब्द शब्दस्य संदर्भे प्रदीप उद्योत भाष्यालोके यद् विचारो दत्तोऽस्ति तेन कश्चित् क्वचित् आंशिको संवादः पाश्चात्य विचारकाणां नप्यस्ति। यथा कश्चित् चेस्टरफील्ड नामकः पाश्चात्य विद्वान् वर्तते। अर्थात् कथनस्य अभिप्रायोऽयं वर्तते यत् पतंजलि मुनिना बहु विचारः कृतः वर्तते पश्पशान्निके। तत्र पूर्वपक्षाः उत्तरपक्षाश्च बहवो प्रदत्ताः वर्तन्ते। लम्बायमानं व्याख्यानम् अस्मिन् सन्दर्भे प्राप्यते। तत् क्वचित् यः विषयः वर्तते उल्लिखितः तस्य छायामात्रम् अनुहरन्तः दृश्यन्ते पाश्चात्य विद्वांसः। तेषु विद्वत्सु केचन वर्तन्ते येषाम् आशयः वाक्ये ये शब्दाः भवन्ति शब्दानां विषये, यतो हि अक्षरसमूहो पदं पदानां समूहः वाक्यम् इति भणितिर्विद्यते अस्माकं भारतीय शास्त्रस्य। तद् आलोके एव तेपि शब्दम् आश्रित्य स्वकीयान् विचारान् प्रस्तुवन्तः दृश्यन्ते। येषु कश्चित् चेस्टरफील्ड नामकः विद्वान् वर्तते। स कथयति वर्ड्स आर द ड्रेस ऑफ थॉट्स। अस्य तात्पर्यम् इदं वर्तते यत् विचारस्य वेशभूषा शब्दः वर्तते इति। वर्ड्स आर द पेग्स टू हैंग आइडिया ऑन। अर्थात् शब्दाः तादृक् वर्तन्ते कीलवत्। यथा हिंदी भाषायाम् उच्यते यथा अर्गनी इत्यादि यदा बाहर से कोई आता है और कपड़ा निकाल कर उसको टांग देता है तो औलम बनते, तद्वदेव शब्दः वर्तते कीलवत् तत्रैव विचाराः अवलम्बन्ते इति बीचर् नामकः कश्चित् विद्वान् कथयति। वर्ड्स आर द इंस्ट्रूमेंट्स दैट मेक थॉट पॉसिबल। शब्दाः साधनभूताः वर्तन्ते विचाराणाम् इति कथयति जुडो नामकः कश्चित् विद्वान्। एतद् अतिरिच्य इंडो यूरोपियन भाषा समूह संदर्भे भाषा विज्ञान विषये यत्र संस्कृतम् अपि मन्यते कथयति तस्मिन् संदर्भे विलियम जे लॉन्ग स्वकीय ग्रंथे यत् in all the languages Sanskrit, Iranian, Greek, Latin, Celtic, Teutonic are recognized the same root words. तस्मिन्नेव प्रकरणे अग्रे कथयति words are the windows through which we see the soul of this world people. तात्पर्यमिदमस्ति यत् शब्दानां व्यवहार प्रयोगः अति प्राचीन कालादेव परंपरया आगच्छन् वर्तते। येषु पूर्वपुरुषाणां यथा वैदिक संदर्भे ऋषीणां मनोभावः स्थितोऽस्ति इति तात्पर्यं वर्तते। संक्षिप्त रूपेण भाषा संदर्भे एतदेव उक्त्वा अग्रे प्रकृतं यद् वर्तते तद् अनुसरामि। वैदिक लौकिक संस्कृत भाषयोर्मध्ये कः भेदः विशेष रूपेण सामान्यतया च एतत् अहं व्याहरामि।
लोके वैदिकं संस्कृतं लौकिकं च संस्कृतम् इति द्विविधं संस्कृतं प्रसिद्धं मन्यते। तयोरेव अपभ्रंशाः अन्यास्य काश्चन भाषाः पाली प्राकृतादयः सन्ति। एतत् संस्कृतं यदस्ति वैदिक मंत्रेषु ब्राह्मणेषु आरण्यकेषु उपनिषत्सु च तदस्ति वैदिकं संस्कृतम्। ब्राह्मण ग्रंथादिषु स्थिता संस्कृत भाषा भूयसी प्रभाविता अवलोक्यते वैदिक मंत्र भाषया। तथापि उभयोरपि भेदः स्पष्टः प्रतीयते। ह वै इत्यादि इत्यादीनां विशेष ध्वनि वाचकानां पदानां प्रयोगो दृश्यते ब्राह्मणेषु, परंतु मंत्रेषु तावान् प्रयोगो तयोः ह वा इत्यनयोः नावलोक्यते। विशेष रूपेण कस्यचित् कथानकस्य संदर्भे एतयोः द्वयोः प्रयोगः दृश्यते। ब्राह्मण भागस्य संस्कृत शैल्याः प्रवाहः आरण्यक उपनिषत्स्वपि प्रायशः यथावदेव दृश्यते। उदाहरण रूपेण एतत् सम्यक् अधिगन्तुं शक्यते। यथा मन्त्रस्य भाषा कीदृशी भवति इति तत्र मम कश्चित् अभिनिवेशः मंत्रोदाहरणम् अत्र प्रस्तौमि। यज्ञा यज्ञावो अग्नये गिरा गिरा च दक्षसे प्र वयम्। तत्रैव ब्राह्मण वाक्यं क्वचित् वर्तते। ऋत्विजो हैव देवयजनम् ये ब्राह्मणाः शुश्रुवागुस्सो नूचानः विद्वागुसो याजयन्ति सैवावलैतन्नेदिष्ठतमामिव मन्याम इति। आरण्यकं कथं संस्कृतं भाषते इति। एतां वाव प्रजापतिः प्रथमां वाचं व्याहरेदेकाक्षरद्वयक्षरं द्वयक्षरां ततेति तातेति। उपनिषद भाषा। सा होवाच अहं वै त्वा याज्ञवल्क्य यथा भाष्यो वा वैदेहो गृहपुत्र उच्यं धनुरधिज्यं कृत्वा तौ बाणवन्तौ। उपर्युक्तानां वैदिक गतवाक्यानां पठनेन संस्कृत भाषायाः वैदिक कालीनस्य स्वरूपं स्पष्टं भवति। इदानीं वैदिक संस्कृतस्य लौकिक संस्कृतेन तुलनात्मकाध्ययनेन विशेषो हि कश्चित् दृष्टिपथम् आयाति, तस्य वर्णनम् अत्र प्रस्तूयते। वैदिक संस्कृते अधोलिखितानि कतिपयानि विशिष्टानि तत्त्वानि सन्ति वैदिक भाषायां। यथा वैदिकी भाषा आर्षि भाषा भवति। ऋषीणां भाषा अस्ति वैदिक संस्कृत भाषा। सा च भाषा लौकिक संस्कृत नियम निबद्धा प्रायशः नास्ति। अस्याः भाषायाः सम्पूर्णम् अर्थं तात्पर्यं व्युत्पत्तिं च सम्यक्तया न कोऽपि ज्ञातुं प्रभवति मानवेषु। अस्याः भाषायाः शैली क्वचित् लोकावगमन दृष्ट्या अत्यन्तमेव सरला प्रवाहमयी सामान्य संस्कृत व्याकरणाध्ययनेनापि बोध्या साध्या चास्ति। क्वचिच्च अत्यन्तमेव दुरूहा असाध्या चास्ति, यथा क्रमेण उदाह्रियते। सूर्य एकाकी चरति चन्द्रमा जायते पुनः अग्निर्हिमस्य भेषजं भूमिरावपनं महत्। अत्र मंत्रे प्रत्येकं क्वचित् तावत् भेषजं सामान्यतया यद् माध्यन्दिन संहितायां एकजम् इति वक्तुं शक्यते, अन्यत्र तावत् भेषजम् इति। अत्र मंत्रे प्रत्येकं पदं सामान्य संस्कृत भाषा साहित्ये प्रयुक्तं दृश्यते। लौकिक व्यवहारे च सामाजिकेषु च जनेषु एतत् सामान्या या संस्कृत भाषा वर्तते तस्यामेव भाषायाम् एषः मन्त्रः निबद्धः प्रतीयते। अतएव क्वचित् काठिन्यं न प्रतीयते। तथैव क्वचित् अत्यन्तमेव कठिनं प्रतीयते वैदिकं संस्कृतं। तथा ऋग्वेदे एव उलूकयातुं शुशुलूकयातुं जहिष्वयातुं मुतलोकयातुं सुपर्णयातुं मुतगृध्रयातुं दृशदेव प्रमृणरक्ष इन्द्र। अत्र सामान्य संस्कृत व्याकरण ज्ञानेनापि अर्थावगमनं दुरूहं प्रतीयते। अस्यार्थ ज्ञानाय
लौकिक संस्कृत ज्ञानेन सह प्रासंगिकं तत्त्वज्ञानं त्रिविध ऋचां प्रवृत्त्यादि पदार्थानां ज्ञानं चास्ति आवश्यकम्। यथा हे इंद्र रक्ष इत्यस्मिन् तात्पर्यार्थे उपर्युक्तायाः ऋचः सर्वे पदार्थाः अन्विताः सन्ति। अतएव तत्र अस्माभिः दार्शनिक दृष्ट्या विचारः कर्तव्यः। एवं दार्शनिक दृष्ट्या यदा अस्मिन् अस्य मन्त्रस्य उपरि विचारं वयं करिष्यामः तदा दार्शनिक भावस्य ज्ञानं दार्शनिक सिद्धान्तानां ज्ञानं किमपि आवश्यकं वर्तते इति मम भावः। तथैव अन्यावस्था तद्वदेव हे इंद्र इत्यस्मिन् तात्पर्यार्थे ऋग्मन्त्राणां सर्वेषां पदार्थानाम् अर्थोऽस्ति विधेयः। आदर्शभूता विद्वत् समाजे यं ऋक् वर्तते तथैव यथा द्वा सुपर्णा सयुजा सखाय इति मंत्रः ऋग्वेदे दार्शनिक भाव भरिता ऋक् इयं दृश्यते। तथैव अन्यावस्था वैदिक संस्कृतस्य श्रौत सूत्रेषु इदानीं यावत् वैदिक संहितायां कीदृशी वैदिक संस्कृत भाषा वर्तते, ब्राह्मण आरण्यक उपनिषत्सु च कीदृशी वैदिक संस्कृत भाषा वर्तते तथैव एवं इदानीं तृतीय चरणे उच्यते विकासक्रमेण श्रौत ग्रंथेषु एवं गृह्य ग्रंथेषु कीदृक् संस्कृत भाषा वैदिकी भाषायाः छायाम् उपगृह्य प्रवर्तिता वर्तते इत्यत्र कश्चित् अभिनिवेशः मम वर्तते। अतः वैदिक संस्कृतस्य श्रौत सूत्रेषु गृह्य सूत्रेषु च दृश्यते यत्र लक्षणं यत्र लौकिक संस्कृत भाषायाः वैदिक संस्कृत भाषायाश्च विस्तृत लक्षणं प्रस्तूयते। तयोः पारिभाषिक शब्दा अपि अलौकिका एव दृश्यन्ते, येषाम् अपभ्रंश शब्दाः अद्यापि भारतीय समाजे व्यवहारे च अवलोक्यते। यथा कात्यायन श्रौत सूत्रे अथातोऽधिकारः इत्यत्र पूर्वं सूत्रं लौकिक संस्कृत संवाहकं प्रतिभाति, तथैव फलयुक्तानि कर्माणि इत्यत्रापि, तथैव अग्निहोत्रगुं भूत्वा ब्रह्माणं वृणीते ब्रह्मनिष्ठं भूपते भुवनपते महतो भूतस्य पते ब्रह्माणं त्वां वृणीमहे इति। अत्र अग्निगुं भूत्वा इत्यत्र मान्त्रिक गुं युक्ता संस्कृत भाषायाः मान्त्रिक गुं युक्त संस्कृत भाषायाः उपयोगः दृश्यते। तथैव ब्रह्म सदनादि शब्दाः श्रौतजज्जीयाः पारिभाषिक शब्दाः अपि तत्र प्रयुक्ताः दृश्यन्ते। तथैव पारस्कर्गीय सूत्रे उदपात्रगुं शिरस्तो निदधात्यापो देवेषु जाग्रतः अत्रावधेयमस्ति उभयत्र यत् गुं इत्यस्य प्रयोगो विधीयते परंपरागत वैदिक मंत्र पाठेषु। छन्दोवत् सूत्राणि भवन्ति इति निर्देशात् प्रतीयते यत् सूत्राणामपि पाठः प्राचीने काले स्वाध्यायवत् एव भवति स्म। अतश्च परमेतद् विवेचनीयमस्ति यत् माध्यन्दिन शाखा सामवेदीय शाखास्वपि वैदिक पदानाम् उच्चारणं विशिष्टं भवति स्म पूर्वं। यथा ओग्नायि हरि ओम सहस्रशीरेखा पुरुषः सहस्राक्षः इत्यादि इत्यत्र सहस्रशीरेखा इत्यत्र यद्यपि शीर्षा इति शब्दः वर्तते परन्तु परम्परानुगुणम् अस्य उच्चारणं सहस्रशीरेखा इति उच्यते इति वैशिष्ट्यं प्राचीनतमायाः वैदिक भाषायाः। एतत्तु वर्तते वैदिक भाषागतानां पदानाम् उच्चारण प्रक्रिया वैशिष्ट्यं यस्य व्यावहारिक क्षेत्रे प्रयोगस्य प्रमाणम् इदानीं नोपलभ्यते। परन्तु ऋषीणां समाजे नित्यस्याः वैदिक भाषायाः उच्चारण वैशिष्ट्यं वेदपाठ प्रसंगे यज्ञ प्रसंगे च निश्चिन्तते स्म इति अनुमीयते। अतएव
कात्यायनादि स्रोत सूत्रे उक्तमस्ति मंत्रे स्वर क्रिया यथा नातम विशेषात् अर्थात येन स्वरेण संहितायां मंत्रो हि पठितः तथैव कर्मणि प्रयुज्यमानोऽपि मंत्रः प्रयुज्यः इति एकः पक्षः। अन्यः पक्षः कथयति आशिक स्वरोपपन्न मंत्रोपदेशात् अर्थात प्रयोग काले यज्ञानुष्ठान काले ब्राह्मण ग्रंथ स्वरेण मंत्राः प्रयुज्याः न संहिता स्वरेण। उत संहिता स्वरेण युक्तस्य मंत्रस्य पुनर्ब्राह्मण स्वरेण स्वरान्तरोपदेशात् अतो न संहिता स्वरः। कथनस्य अभिप्रायो अयं वर्तते यत् ब्राह्मणं नाम कर्मणस्तन्मन्त्राणां च व्याख्यानग्रन्थः। ये मंत्राः उक्ताः संहितासु तेषां मंत्राणां व्याख्यानं पूर्णतया सम्यक्तया एवं आदिभौतिक आदिदैविक आध्यात्मिक दृष्टिभिः तावत् तत्र ब्राह्मणेषु व्याख्या उपलब्धा वर्तते। तत्र तावत् ब्राह्मण ग्रन्थानां स्वराः भिन्नाः वर्तन्ते संहिता स्वरेभ्यः। अतएव यज्ञ काले यज्ञ संपादन काले प्रश्न समुदेति यत् मंत्र संहिता भागस्य स्वरः प्रयोक्तव्यः अथवा ब्राह्मण भागस्य। यदि मंत्र भागस्य स्वरः उपयुज्यते तदा तावत् ब्राह्मण भागेनैव ब्राह्मणानां वाक्यानां विधिवाक्यानाम् एव आधारेण तावत् तत्र यज्ञाः अनुष्ठीयन्ते। अतएव स्वर विवादो तत्र भविष्यति। तत्र शंका समुदेति कथमः स्वरः प्रयोक्तव्यः इति। अत्रैव अस्यैव स्फोरणम् अस्यैव स्पष्टीकरणम् अनेन तावत् वाक्येन मया विहितम्। इदानीं प्रश्नः समुदेति कोऽस्ति भाषिकस्वरः। अथ उच्यते छन्दोगा बहदृचाश्चैव तथा वा जसनेयिनः उच्च नीच स्वरं प्राहुः सा वै भाषिक उच्यते। भाष्ये सिद्धान्तयति तानो वा नित्यत्वात् अर्थात उदात्तादि स्वर रहित एक श्रुतिरेव मंत्राणां स्वरो भवति न संहिता स्वरो नापि ब्राह्मण स्वरः। कुतः नित्यत्वात् वर्ण स्वरूप मात्रोच्चारण विनाभूतत्वात् इत्यर्थः। स्वरान्तरस्य अनियतत्वात्। उक्ते अर्थे व्याकरणं पुनः प्रमाणयति। एक श्रुति दूरात् संबुद्धौ यज्ञ कर्मणि सुब्रह्मण्यासाम जप न्यूंक याजमान वर्जम इति व्याकरण सूत्रम अष्टाध्याय्याः। अर्थात दूरात् आवाहने सुब्रह्मण्य निगद साम जप न्यूंक याजमान भिन्न ये मंत्रा यज्ञ कर्मणि प्रयुज्यन्ते तेषु च एक श्रुति स्वरः स्यात्। एतच्च जैमिनिना अभिनिर्धारितम्। इदानीं यावत्तु संहितायाः भाषा ब्राह्मणारण्यक उपनिषदां भाषाभ्यः भिन्ना अस्ति इति क्वचित् इति निरूपितम्। एषोऽपि वैदिक संस्कृत भाषायाः विकासक्रमः वर्तते यस्य वर्णनम् इदानीं यावत् मया विहितम्। इदानीं पाणिनीय संस्कृत व्याकरण दृष्ट्या वैदिक लौकिक संस्कृतयोः व्याकरण प्रकृति प्रत्यादीनां साम्यं वैषम्यं च किंचित् मया व्याहर्यते। वैदिक संस्कृत भाषा प्रायशः स्वर संकेत प्रधाना भाषा भवति। वैदिक संस्कृत भाषा प्रायशः स्वरांकन प्रधान भाषा भवति यस्य निर्धारण ग्रंथाः सन्ति पाणिनीय संस्कृत व्याकरणं प्रातिशाख्यानि शिक्षा ग्रंथाश्च। वैदिक मंत्र ब्राह्मणेषु उदात्तादि स्वराः दृश्यन्ते। एतन्मन्यते यत् पूर्वं वैदिक संस्कृत भाषा या देव भाषा अपि संस्कृतत्वेन मन्यते। अर्थात संस्कृतं नाम दैवी वाक् इति कवेः यत् या विद्यते तत्र उभयत्र प्रवर्तते। वैदिक भाषायामपि एवं च लौकिक संस्कृत भाषायामपि। अतएव मया व्याहृतं संस्कृतत्वेन। यत्र यत्र स्थिता पाणि पाणि तत्रैव तिष्ठति इति वाक्येन मंत्र ब्राह्मणयोरुच्चारणे यज्ञानुष्ठाने च व्यवस्थित रूपेण स्वरानुकूलेन हस्त संचालनेन सह ऋषिवाक्यानि मंत्र ब्राह्मणानि उच्चार्यन्ते स्म वैदिक काले इति अस्माभिः अनुमीयते। अक्षर पदगत स्वरानुच्चारण काले हस्त संचालनेन देवाः प्रार्थ्यन्ते स्म।
अस्य भावोऽयं प्रतीयते यत् वेद मंत्र पाठस्य भावो हि अनुद्यते अनुद्यते स्म प्राचीने काले स्वर संचारणेन। यथा व्यवहारिके काले यदा वयं वार्तायां व्यापृताः भवामः तदा क्वचित् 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 हस्तसञ्चालनमपि भवति। तद्वदेव अवकलय्यते प्राचीने काले वैदिके काले अपि स्वरसञ्चारणेन अपि संकेतः कश्चित् अभविष्यत् इति मदीया स्वकीया कल्पना वर्तते। अतएव अस्य भावयम् अर्थावगमनं प्रायशः तद् हस्तचालन संस्कारेण द्योत्यते स्म प्राचीने वैदिके काले, यस्य विकासो हि सामवेदे विशेषरूपेण अवलोक्यते। लोके च अद्यापि शास्त्रीय संगीत स्वरेषु प्रतीयते ताललय निबन्धनेषु भागवतादि पुराणेषु भक्ति गीतेषु तदेव प्रतीयते। हस्तमुद्रया अतिशय मनोभावाभिव्यञ्जनस्य माध्यमरूपेण कंठस्वर हस्त संचालित स्वराः प्रयुज्यन्ते स्म प्राचीने काले। तस्यैव कोमल भाव नाट्यशास्त्रे प्रतिपादितोऽस्ति वैदिक स्वर प्रभावेनैव। अतएव उच्यते अवस्थानुकृतिर नाट्यम नृत्यं ताललयाश्रितम्। अतः तथैव अणियस्त्वाच्च शब्दस्य संज्ञाकरणं व्यवहारार्थं लोके यास्य वचनादपि स्वरानुकूल पद प्रयोगस्य प्राचीने काले व्यवहारिकत्वं सूच्यते। तथा च उपर्युक्तैः वैशिष्ट्यैः सह सन्ति अन्यान्यपि वैशिष्ट्यानि वैदिक भाषायाः येषाम् अवकलनम् अवलोकनं च वैदिक लौकिक संस्कृत व्याकरण प्रक्रियायाः माध्यमेन निर्मितानां शब्दानां सुबन्त तिङन्तानाम् अध्ययनेन सम्यक् ज्ञातुं शक्यते। वस्तुतः आर्षि भाषा या वैदिकी संस्कृत भाषा वर्तते सा तु कालान्तरे संभवतः निरुक्त काले प्रातिशाख्य काले च व्याकरण प्रक्रियया व्यवस्थापिता जाता आसीत् वा। तथैव पाणिनीय संस्कृत व्याकरणमपि पूर्वतनीयान् इमान् प्रातिशाख्य ग्रन्थान् आश्रित्य, यद्यपि अत्र मतभेदः वर्तते प्रातिशाख्यानि पूर्वरचितानि अथवा पाणिनीय सूत्राणि पूर्वरचितानि सन्ति इति, परन्तु अत्र विवादस्य विषयः नास्ति। मम पक्षः अत्र उपस्थाप्यते। प्रातिशाख्य ग्रन्थान् आश्रित्य त्रिमुनिभिश्च अनुसन्धानाधारेण दिव्य दृष्ट्या च वैदिक पदानां यथा सम्भवं व्याकरण दृष्ट्या विश्लेषणं विहितम् अस्ति। भगवान् पाणिनिः, कात्यायनः, पतञ्जलिः, भर्तृहरिश्च वैदिक पदानां मर्यादारक्षणाय वेदाङ्गत्व धर्मं च व्याकरणस्य निर्वहणाय यथा दृष्टं स्वरूपं वैदिक पदानां स्वव्याकरण प्रज्ञया संरक्षितवन्तः। तत्रैव लौकिक संस्कृतस्य विकासक्रमे वैदिक पदानाम् अभ्यर्हणीयं स्थानं स्थापयितुं षष्ठीयुक्तश्छन्दसि वा इति सूत्रस्य तात्पर्यरूपेण उद्घोषितं तैः मुनिभिः। यद् वैदिक संस्कृत व्याकरण नियमाः वैकल्पिक रूपेण प्रायशः प्रवर्तन्ते। अतः षष्ठीयुक्तश्छन्दसि वा इत्यत्र यथा वयं पठामः वैदिक प्रक्रियायां वा इत्यस्य पृथक् गणना भवति सूत्र निर्माणाय, यस्य अर्थो भवति वा छन्दसि, अर्थात् छन्दसि वेदे सर्वे नियमाः वैकल्पिकाः भवन्ति इति भावेन अत्र अस्य सूत्रस्य उल्लेखः मया विहितः वर्तते। यथा वैदिक तथैव यजुर्वेद प्रातिशाख्ये लौकिकानाम् अर्थपूर्वकत्वात् न समत्वात् इति सूत्रद्वयेन एतत् साधितं यत् समत्वात् अर्थात् तुल्यत्वात् शब्दानां यैव वैदिकास्तैव लौकिकास्तैव तेषाम् अर्थः इति विचारेण वैदिक लौकिक शब्दयोः अभेदाधिक्यं प्रतिपाद्य यद् विशिष्टं वैदिक पदेषु तेषां विषये एव प्रातिशाख्ये स्वसंस्कार संबद्धे नियम निर्मिते संकल्पः स्थापितः।
तदतिरिच्य पाणिनीय संस्कृत व्याकरण माध्यमेन वैदिक पदानां यथा समूह व्याकरण प्रक्रिया व्यवस्थीकृता विद्यते। एतेषां वैदिक पदानां मर्यादा पालनाय सिद्धान्त कौमुदीकारेण श्रीमद् भट्टोजी दीक्षितेन यानि वैदिक व्याकरण संबद्धानि पाणिनीय अष्टाध्याय्याम् अष्टसु अध्यायेषु विकीर्णानि सूत्रान्यासान् तानि संगृह्य अष्टाध्यायेषु निरूपितानि सन्ति। अनेन प्रकारेण आचार्य पाणिनिं प्रति पूजा भावम् उद्भाव्य वैदिक पदानां मर्यादापि तेन श्रीमता दीक्षितेन सम्यक् परिपालिता अस्ति। अत्र कतिपयैः उदाहरणैः वैदिक लौकिक संस्कृतयोः मौलिको भेदः प्रदर्श्यते। श्रीमता दीक्षितेन रचितायाः वैदिक प्रक्रियायाः अथवा वैदिक सर्व प्रक्रियायाः आधारेण अत उदाहरणानि कतिचिदानि मया प्रस्तुयन्ते। वैदिक प्रक्रियायां सुबन्ध प्रकरणे यथा पुनर्वसु इति एकवचनं रूपम् अपि वेदे प्रयुज्यते। पुनर्वसु पुनर्वसु इति द्विवचनान्त पदम्। यतोहि पुनर्वसौ पुनर्वसु नक्षत्रे द्वे नक्षत्रे अर्थात पुनर्वसु इति एकवचनं यदुच्यते एक वचने यदुच्यते वैदिक भाषायां तत्रापि द्वयोः नक्षत्रयोः संयोगः तत्र प्रदर्श्यते। अस्मादेव कारणात् लौकिक संस्कृते पुनर्वसु इति पदं प्रयुज्यते। तथैव विशाखा विशाखे इति वैदिक भाषायां विशाखे इति लौकिक संस्कृत भाषायां प्रयुज्यते। इदानीं विशिष्टः कश्चित् प्रयोगः दृश्यते घी संज्ञा प्रकरणे। तस्मिन् सन्दर्भे कश्चित् मम अभिनिवेशः वर्तते। लौकिक संस्कृते सखि शब्दं हित्वा इकारान्त उकारान्त शब्दानां स्त्रीलिंग भिन्नानां तथा च समासे पति शब्दस्य घी संज्ञा भवति। यदि तन्नियमः नास्ति। अतएव क्षेत्रस्य पतिना इति उदाहरणे षष्ठ्याः विभक्तेः योग कारणादपि अर्थात असमासे अपि पति शब्दस्य घी संज्ञा विधीयते। येन आंगो नास्त्रियाम् इति सूत्रेण तृतीया विभक्तेः का इत्यस्य स्थाने घी संज्ञा कारणात् न इति विधीयते। अतएव पतिना इत्येव वैदिकं रूपं निर्मीयते विकल्पेन एवं तद्वत् अन्यमपि लौकिकं रूपं प्रचलत् एव क्वचित्। लोके तु भूपतिना क्षेत्रपतिना इत्यादि समस्त पदयोरेव घी संज्ञा कारणात् न आदेशे कृते क्षेत्रपतिना भूपतिना इति रूपद्वयं निर्मीयते। तथैव लौकिक संस्कृत भाषायां नभसा तुल्यं नभोवत् भवति। तत्रैव वैदिक संस्कृते भ संज्ञा कारणात् ऋत्वाभावे नभस्वति रूपं तेन तुल्यं क्रिया चेदवती इति सूत्रेण वति प्रत्यये सति भवति। तथैव वैदिक संस्कृते वृषणवसु वृषणास्व इति रूपेपि भवतः, परन्तु लौकिक संस्कृते वृषवसु पदत्वात् वृषास्वश्च रूपे भवतः। तथैव उपसर्गाः क्रियायोगे ते प्राग्धातोः इत्यनयोः सूत्रयोः नियमानुसारं क्रियायाः पूर्वम् उपसर्ग योगो भवति लौकिक संस्कृते, परन्तु वैदिक संस्कृते तु तदतिरिच्य छन्दसि परेपि व्यवहिताश्च इति सूत्रद्वय नियमात् पाणिनेः वैदिक प्रक्रिया प्रसंगे धातोः पश्चात् व्यवहिताच्चापि उपसर्ग योगो दृश्यते। उदाहरणं यथा आमन्त्रैरिन्द्र हरिभिर्याहि। अत्र आ इति उपसर्गानन्तरं मन्त्रैरित्यादि शब्दाः शब्देषु अक्षराणि च सन्ति। ततश्च याहि इति क्रियापदं विद्यते। छन्दसि परेपि इत्यस्य उदाहरणमस्ति हरिभ्यां याहि ओक आ। अत्र याहि इति क्रियापदं पूर्वं विद्यते, आ इति उपसर्गश्च तदनन्तरम्। अतः लौकिक संस्कृतात् भिद्यते वैदिकं संस्कृतम्।
तथैव तृतीया च होच्छन्दसि इति वैदिक प्रक्रियागत सिद्धांत कौमुद्याः सूत्र नियमात् उद् धातोः कर्मणि तृतीया विभक्तिरपि भवति यथा यवाग्वाग्निहोत्रं जुहोति। तथैव लौकिक संस्कृतस्य लुङ् लकारे अचैषीत् इति क्रियापदस्थाने वेदे चिकेयामकः इति रूपम्, अरिरमत् इत्यस्य स्थाने रमयामकः इति वैदिकं रूपम्, अरेदिषु इति लौकिक संस्कृतस्य स्थाने विदामक्रन् इति वैदिकं रूपम् अपि निर्मीयते। अनेनैव प्रकारेण अगौतम इति लौकिक संस्कृत पदस्य स्थाने वैदिकं रूपम् अजुगुपतम् इति रूपं निर्मीयते। तथैव सुधीवा सुधीवा सुपीवा इत्यादि वैदिक पदानि विशेष रूपेण मनिनादि प्रत्येभ्यः निर्मीयन्ते। तथैव लोड अर्थे लुङ् यथा अकरं लिङ्गर्थे लेट् इत्यादि लकाराः वैदिक संस्कृते दृश्यन्ते अद्यापि। एतदत्रावधेयमस्ति यत् उपर्युक्ताः सर्वे विषयाः नियमाः पाणिनीय संस्कृत व्याकरणस्य विशेष नियमाः सन्ति। तद् व्यत्यय प्रधानाः बाहुलक नियम प्रधानाश्च सन्ति। यथोक्तं सुप्तिम् उपग्रह लिंग नराणां काल हल च स्वर कर्तृयङां च व्यत्ययमिच्छति शास्त्र कृदेशां सोऽपि च सिद्ध्यति बाहुलकेन। विशेष रूपेण क्रियार्थ क्रिया प्रसंगे लौकिक संस्कृते यत्र तुमुलौ क्रियायां क्रियार्थायाम् इति सूत्रेण तुमुनादि प्रत्ययाः भवन्ति, तत्रैव वैदिक संस्कृते तुमर्थे पंचदश तावत् प्रत्ययाः निर्धारिताः वर्तन्ते। यथा से सेन से सेन असे असेन क्षे कसेन अध्यय अध्ययन कद्धय कद्धेन सद्धय सद्धेन तवै तवेन तवेन इति प्रत्ययाः सन्ति। सध्येन इत्यस्य पिबध्यै, तवै इत्यस्य उदाहरणं दातवै, तवेन सूतवे, तवेन कर्तवे। अत्रावधेयमस्ति यत् कद्धै कद्धेन सद्धै सद्धेन इत्यादि प्रत्ययोगेन शब्द रूपे न कश्चित् भेदः, परन्तु वैदिक स्वरे भेदो दृश्यते। तन्माध्यमेन च वाचिको अर्थ भेदोऽप्यवलोक्यते। तथैव तुमन इति प्रत्ययस्य स्थाने अन्येपि प्रत्ययाः क्वचित् निपातनात् अपि भवन्ति। यथा प्र कै इति प्रययि प्रयातुम् इत्यर्थे, रोढुम् इत्यस्य अर्थे लौकिक संस्कृतस्य रोढुम् इत्यस्य अर्थे रोहिष्यै इति लौकिक संस्कृते, तथैव द्रष्टुम् इत्यस्य अर्थे दृशे, विख्यातुम् इत्यस्य अर्थे विख्ये इति। एतदतिरिच्य बहुलादयः प्रत्ययाः अपि तुमुनर्थे भवन्ति। अनेनैव प्रकारेण क्वचित् तावन्तस्य पदस्य स्त्रीलिङ्गे स्थाने नीशन्तं पदं निर्मीयते। यथा दीर्घजीवा इत्यस्य स्थाने वैदिक साहित्ये दीर्घजीवी इति पदम् अपि भवति। अनेनैव प्रकारेण तद्धित पदेऽपि वेदे विशेषो अवलोक्यते। यथा यत्र लौकिक संस्कृते ठक् प्रत्ययो भवति तत्रैव वेदे ठक् प्रत्ययो अवलोक्यते। यथा वार्षिकम् इति शब्दः, यद्यपि ठक् ठक् प्रत्ययोः योगेन निर्मिते पदे स्वरूपे आकारे अर्थे वा न कश्चित् भेदः, परन्तु वेदे ठक् प्रत्यान्ते पदे विशेषस्वरो विलीयते इति धिया प्रत्यय परिकल्पना अत्र विहिता वर्तते। यथा नित्यादेर् नित्यम् इति सूत्रेण यः प्रत्ययान्त शब्दः यः वर्तते तस्य आदुदात्तः स्वरः भवति। अनेनैव प्रकारेण अश्विमान मत्वर्थे मासतन्नोः मधोर्
य च इत्यादि छान्दसूत्रैः मध्व्यादेव शब्दाः वैदिक साहित्ये निर्मीयन्ते। तथैव सः इत्यस्य मा माग स्थ इत्यनयोः परयोः जातयोः स्वः इत्यस्य सभः इत्यादेशो भवति भेदे, यथा सोमः सदस्थम् इति। तथैव ततुरि जगुरि इत्यादि शब्दाः किकिनादि प्रत्यय माध्यमेन निर्मीयन्ते। अनेनैव प्रकारेण उपस्क इत्यादि पदानि भेदे दृश्यन्ते। पाणिनीय अष्टाध्याय्यां प्रायशो 12 वारं बहुलं छन्दसि इति सूत्रस्य पाठः वर्तते, परन्तु भिन्न भिन्न प्रकरणे यैः प्रकरण विशेषेषु लौकिक संस्कृत रूपेभ्यः भिन्नानि वैदिक पदानि साधूनि भवन्ति इति साध्यन्ते। पाश्चात्य विद्वान् मैक्डोनलः कथयति यत् लेट् लकारस्य भेदेव दर्शनं भवति। उक्तं यथा अन्यत्रापि लट् वर्तमाने लेट् भेदे छन्दो मात्र गोचर इत्यादि। कथनस्यास्य विदुषः प्रयोजनमस्ति यत् पूर्वं लेट् लकारस्यापि संस्कृते प्रयोगो भवति स्म, यस्य कालान्तरे बाधो जातः। एतत् ऐतिह्यं वेदेव रक्षति। तथैव ड ढ इत्यनयोः स्थाने विशेषध्वनेः श्रवणं वेदे स्वरयोर्मध्ये प्राप्ते सति भवति इति वैचित्र्यं वेदस्य। लोके यत्र गृह्णामि रूपं निर्मीयते तत्रैव भेदे अवलोक्यते गृह्णामि इति ह्रे ग्रहोर्भस् छन्दसि इत्यादि नियमात्। वैदिक संस्कृत लौकिक संस्कृतयोर् भेद विचारणायाः क्रमे सांसारिक भाषोत्पत्ति, भाषा विकासः, भाषा परिवर्तनादयोऽपि विषया दृष्टिपथम् आयान्ति। लौकिक संस्कृते रलयोः यत्र साम्यं दृश्यते तस्य सूत्रं ब्राह्मणादि ग्रन्थे अवलोक्यते। यथा वृत्तान्तोऽयम् आयाति यत् असुराः देवैः सह स्पर्धां कुर्वन्तः विचारयामासु यत् देवाः यज्ञसाधनेनैव बलवन्तो दृश्यन्ते, वयमपि तावत् यज्ञं कृत्वा बलवन्तः भविष्यामः, अत एव यज्ञं करिष्यामः, तेन ते नष्टाः अविचारकर्मणा भविष्यन्ति इति धिया ते यज्ञम् अनुष्ठितवन्तः। ते द्वेषकारणात् संकल्पादि मन्त्रादि वा पाठे वैगुण्यं चक्रुः। ते अविचारयन् हे हरय इति देवाः उच्चारयन्ति, वयं तु उच्चारयिष्यामः हे अलय इति पदम्। अत्र कारणमेतदेव भविष्यत् यत् ते रलयोरभेद रहस्यस्य ज्ञाता आसन् इति प्रतीयते। अतः मौढ्याः रलयोरभेदम् उच्चारणे मत्वा सफलं तत् फलं प्रत्यपि आश्वस्ताः आसन्। कथनस्य अभिप्रायो वर्तते यत् वैदिक मंत्राः येन क्रमेण पठ्यन्ते तद्वदेव यथा संहितायां पठिताः तत् परिवर्तन विधानं विनैव पाठः कर्तव्यः इति नियमः वर्तते। परन्तु असुराः विचारितवन्तः यत् रलयोरभेदः वर्तते, यदा रकारस्य प्रयोगः हे हरय इत्यस्मिन् पदे देवाः कुर्वन्ति, कथं न वयं हे अलयः इति करिष्यामः इति तेषाम् आसीत् मौढ्यम्। अतो अनेनैतत् बुध्यते यत् वैदिकं संस्कृतम् अद्यतनीयस्याः संस्कृतभाषायाः पूर्वामितिवृत्तिमपि रक्षति। ऋषिमुनीनां यं वैदिकी संस्कृतभाषा प्रकृतिप्रसूता अस्ति, या अन्या कालान्तरीय लौकिक संस्कृतभाषा अन्यासां कालान्तरीय लौकिक संस्कृतभाषादीनां शब्दसाधुत्वम् अपि साधयति। यथा रामायण महाभारत भागवत आदि पुराणेषु क्वचिच्च स्मृत्यादि शास्त्रेष्वपि छान्दस प्रयोगाः प्राप्यन्ते, येन वैदिक पदानां सातत्यं कालान्तरेऽपि सिद्ध्यति इति
अत्र मुख्य मुख्य विषयः मया प्रत्यपादि। तथा च यद्यपि सिद्धान्त कौमुद्याम् अष्टाध्यायाः वर्तन्ते वैदिक प्रकरणस्य एवं सुबन्ध तिङन्तादि क्रमानुसारेण तद्धित प्रकरणगत प्रत्ययानां संदर्भे स्त्री प्रत्ययानां संदर्भे सर्वेषां प्रकरणानां संदर्भे सिद्धान्त कौमुद्याः वैदिक प्रकरण विचाराः एता वर्तन्ते। एवं सर्वेषां वर्णने तावत् समयः अपेक्षितः वर्तते। एवं च प्रातिशाख्यादि ग्रन्थानाम् अध्ययन पुरस्सरमेव तावत् सम्यक् रूपेण संस्कृत लौकिक संस्कृत वैदिक संस्कृतयोः मध्ये भेदस्य अवकल्पना कर्तुं शक्यते। तत्र समयः लगिष्यति। अतएव संक्षिप्त रूपेण अत्रैव मदीयं व्याख्यानं समाप्यते। जयतु संस्कृतम्।